चर्चास्तवः सौन्दर्यविभ्रमभुवो भुवनाधिपत्य सङ्कल्पकल्पतरव्यश्रीपुरे जयन्ति ये ते कवित्वकुमुदप्रकारावबोध पूर्णेन्दवस्त्वयि जगज्जननि प्रणामाः देवी स्तुतिव्यतिकरे कृतबुद्धयस्ते वाचस्पति प्रभृतयोऽपि जडी भवन्ति तस्मान्निसर्गजडिमा कथमोहमत्र स्तोत्रं तव त्रिपुरातापनपत्रीकर्तुं मातस्तथापि भवतीं भवतीव्रताप विच्चित्तये स्तुतिमहानभकर्णधारः स्तोतुं भवानि स भवच्चरणारविन्दं भक्तिग्रहः किमपि मां मुखरीकरोति सूते जगन्ति भवती बिभर्ति जागर्ति तक्षय कृते भवती भवानी मोहं विनत्ति भवती रुणद्धि लीलायितं जयति चित्रमिदं भवत्याः यस्मिन् मनागपि नवाम्बुजपत्रगौरीं प्रसादमधुरां दृशमाददासि तस्मिन् निरन्तरमनङ्गशरावकीर्ण सीमन्तिनी नयन सन्ततयः पतन्ति पृथ्वी भुजोऽप्ययुदयन प्रभवस्य तस्य विद्याधरप्रणतिचुम्बितपादपीठः तच्चक्रवर्तिपदवीप्रणयः स एषः त्वत्पादपङ्कजरजः कनजः प्रसादः त्वत्पादपङ्कजरजप्रणिपातपूर्वैः पुण्यैरणल्पमतिभिः कृतिभिः कवीन्द्रैः क्षीरक्षपाकरदूकुलहिमावदात कैरप्यवापि भुवनत्रितयेऽपि कीर्तिः कल्पद्रुमप्रसवकल्पितचित्रपूजाम् उद्दीपितप्रियतमामदरक्तगीतिं नित्यं भवानि भवतीमुपवीणयन्ति विद्याधराः कनकशैलगृहेषु लक्ष्मीवशीकरणकर्मणि कामिनीनाम् आकर्षणव्यतिकरेषु च सिद्धमन्त्रः मोहतिमिरचिदुरप्रदीपो देवी त्वदङ्घ्रिजनितो जयति प्रसादः देवी त्वदङ्घ्रिनकरत्नभुवो मयूकाः प्रत्यग्रमोक्तिकरुचो मुदमुद्वहन्ति सेवानतिव्यतिकरे सुरसुन्दरीणां सीमन्तसीम्नि कुसुमस्तबकायतिं यैः मूर्धिस्फुरत्तुहिन दीदिति दीप्तिदीप्तं मध्ये ललाटममरायुधर चित्रं ह्यच्चक्रचुम्बि हुतबुक्खनि कानुकारी ज्योतिर्यदेत दिदमम्ब तव स्वरूपं रूपं तरस्फुरितचन्द्रमरीचिघोरम् आलोकते शिरसि वागदिदैवतं यः निस्सीमसूक्तिरचनामृतनिर्झरस्य तस्य प्रसादमधुरा प्रसरन्ति वाचः सिन्दूरपांसु पटलचरुतामिवध्वां त्वत्तेजसा चतुरसस्रपितामिवोर्वीं यः पश्यति क्षणमपि त्रिपुरे विहाय व्रीडां मृडानि सदृशस्तमुनुद्रवन्ति मातमुहूर्तमपि यः स्मरति स्वरूपं लाटारसप्रसरतं तुनिबं भवत्याः ध्यायन्त्यनन्यमनस सस्तमनङ्गताः प्रद्युम्नसीम्नि सुभगत्वगुणं तरुण्यः योऽयं चकास्ति गगनार्णवरक्त्रमिन्दुः योऽयं सुरासुरगुरुः पुरुषः पुरुणानः यद्वाममर्दमिदमन्दकसूदनस्य देवी त्वमेव तदिति प्रतिपादयन्ति इच्छानुरूपमनुरूपगुणप्रकर्ष सङ्कर्षिणि त्वमभिमृश्य यदा बिभर्षि जायेत स त्रिभुवनैकगुरुस्तदानीं देवः शिवोऽपि भुवनत्रय सूत्रधारः ध्यातासि हैमवति येन हिमांशुरश्मि मालामलद्युतिरकल्मषमानसेन तस्या विलम्बमनवद्यमनन्तकल्प अल्पैर्दिनैः सृजसि सुन्दरि वाग्विलासम् आधारमारुतनिरोधवशेन येषां सिन्दूररञ्जितसरोजगुणानुकारी दीप्तं ह्यदि स्फुरति देवि वपुस्त्वदीयं ध्यायन्ति तानिह समीहितसिद्धिसाताः ये चिन्तयत्यरुणमण्डलमध्यवर्ति रूपं तवाभं नवयावक पङ्कपिङ्गं तेषां सदैव कुसुमायुधबाणभिन्न वक्षस्थला मृगदृशे वशगा
भवन्ति त्वामैन्दवीमिव कलामनुफालदेशम् उद्भासिताम्बरतलामवलोकयन्तः सद्यो भवानि सुदयः कवयो भवन्ति त्वं भावना हि तदिदां कुलकामधेनुः सर्वाणि सर्वजनवन्दितपादपद्मे पद्मच्छदद्युतिबिण्डबितनेत्रलक्ष्मी निष्पापमूर्तिजनमानसराजहंसि हंसि त्वमापदमने कविदां जनस्य उत्तप्पहे हेमरुचिरे त्रिपुरे पुनीः चेतश्चिरं तनमगौगवनं लुनीः कारागृहे निगलबन्धनयन्त्रितस्य त्वत्संस्मृतौ झटिति मे निगला सुरुटन्ति त्वां यापि नीतिसुमना इति कुण्डलीति त्वां कामिनीति कमलेति कलावतीति त्वां मालिनीति ललितैत्यपराजितेति देवी स्तुवन्ति विजयेति जयेत्युमेति उद्यामकामपरमात्त सरोजखण्ड चण्डद्युतिद्युतिमपासित शङ्किवकारां मोहाद्विपेद्र कदनोद्यतबोधसिंह लीलागृहां भगवतीं त्रिपुरां नमामि गणेशवटुकस्तुता रतिसहायकामान्विता स्मरारवरविष्टुरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैश्रीभिः कदम्बवनमध्यगा त्रिपुरसुन्दरी पातु नः रुद्राणि विद्रममयी प्रतिमामिव त्वां ये चिन्तयन्त्यरुण कान्तिमनन्यरूपं तानेत्यपक्ष्मलदृशः प्रसभं भजन्ते कण्ठावसक्तमृदुबाहुलतास्तरुण्यः त्वद्रूपकणिरूपण प्रणयायितां बन्धो दृशोस्त्वगुणग्रामा कर्णनरागिता श्रवणयोत्स्व संस्मृतिच्छेदसे त्वत्पादार्चनचातुरी करयुगे त्वत्कीर्तितं वाचि मे कुत्रापि त्वदुपासनव्यसनिता मे देवी मा शाम्यतु त्वद्रूपमुल्लसितताडिम पुष्परक्तम् उद्भावयेन्मदन दैवतमक्षरं यः तं रूपहीनमपि मन्मथ निर्विशेषम् आलोकयत् युरुनितम्बत टास्तरुण्यः ब्रह्मोन्द्ररुद्रहरि छद्रसहस्रश्मी स्कन्दद्विपाननहुताशन वन्दितायै वागीश्वरी त्रिभुवनेश्वरी विश्वमातः अन्तर्बहिश्च कृतसंस्थितये नमस्ते कस्तोत्रमे तदनुवासरमीश्वरायाः श्रेयस्करं पठति वा यदि वा शृणोति तस्योत्सितं फलति राजभिरीक्षतेऽसौ जायेत स प्रियतमो मदिरेक्षणानाम् इति श्रीकालिदासविरचित पञ्चस्तव्यां द्वितीय चर्चास्तवः।